ब्राह्मणो अश्वमुखमासीत् बाहुराजन्यः कृतः भूरो ततश्च यद्वैश्यः बुद्ध्यागं शूद्रो जायत चंद्रमा मनुषो जातः चक्षुः सूर्यो जायत मुखान्तश्चाग्निश्चाः प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं श्रीरिष्टाद्यौ समवत्तदाभ्यां भौमतिसहस्रोत्रादोतसालोकागम् अकल्पयन् वेदाहमेदं वृषं महान्तमादित्यवर्णमतामः परस्तात्तमेवं विद्वानामूर्ध यः भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरदगर्भे अन्तः अजायमानो बहुधा विजायते तस्य वीरा प्रजान्ति यो निमरीचीनां पदविच्छन्ति वेदसः यो देवेभ्यः आदपति यो देवानां पुरोहितः पूर्वयो देवेभ्यो जातः नमो निजाय ब्रह्महर्तुं ब्राह्मणजनयं च देवाग्रेण प्रमङ्गस्तुवैवं ब्राह्मणो विद्यात् तस्य देवाशनवगिरीष्टदे लक्ष्मी च पतिहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणामं मनिषाणा सर्वं मनिषाणित्यन्यो रावणेमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तनः स्वस्तं मानुषभ्यामोद्धं जगादवेषजं जन्नास्पदपदे चञ्जदष्पदे वरसिद्धिविनायक अक्षरपूज्येति वरसिद्धिविनायकस्वामिने नमो नमः यदाक्षरपूजां समर्पयामि ओम शुभकाय नमो मेघनान्ताय नमो कपिलाय नमो गजकर्णकाय नमो लम्बोदराय नमो विगडाय नमो विघ्नराजाय नमो विनायकाय नमो धूमकेतवे नमो गणाध्यक्षाय नमो फालचन्द्राय नमो गजाननाय नमो वक्रतुण्डाय नमो शूर्पकर्णाय नमो हैरम्भाय नमो स्कन्दपूर्वजाय नमो सर्वसिद्धिप्रदायक निरञ्जनाय नमो खड्गकर्णाय नमो सुजनशुद्धाय पूजा समर्पयामि अगरबत्ती వెలిగించి పౌజు పెట్టండి वनस्पत्य फलयद्भिर्यैः नानागन्धेषु सहिता आग्रे सर्वदेवानां लोकोऽयं प्रतिविहिताम् आगमात् दन्तुदेवानां गमनात् दन्तुराक्षसाः वनस्पत्य फलयद्भिर्यैः नानागन्धेषु सहिता आग्रे सर्वदेवानां लोकोऽयं प्रतिविहिताम् वरसिद्धिविनायकस्वामिने नमो नमः धूमाघ्रापयामि साध्यमेकाभियुक्तं मनिनाजूषितं प्रियं गृहाणमङ्गलं ते पन्त्रैलो